हरि ओम जी। Last part mattum I will Bisha small and I will teach again. Yeah. யார் சொல்லணும் இன்னைக்கு? ஜி. கோபாலனோட முடிஞ்சது ஜி நேத்து. ஓகே. சரி ஆரம்பிக்கலாமா? வீடியோ ஆன். नमस्कारं। ॐ सहना भवतु सहनौ पुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्तिः शान्तिः शान्तिः। ब्रह्मविदा आप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्माद्वा एतस्मादात्मन आकाशः सम्भूतः आकाशात् वायुः वायोरग्निः अग्निरापः अद्यः पृथिवी पृथिव्या ओषधयः ओषधीभ्योऽन्नम् अन्नात् पुरुषः सवायेष पुरुषोन्नरसमयः तस्येतमेव शिरः अयं दक्षिणः पक्षः अयमुत्तरः पक्षः अयमात्मा इदं पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति अन्नाद्वै प्रजाः प्रजायन्ते या काश्च पृथिवीगश्रुताः अतो अन्नेनैव जीवन्ति अतैनदपि यन्त्यन्ततः अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते सर्वं वै तेन्नमाप्नुवन्ति येन्नं ब्रह्मोपासते अन्नगुं हि भूतानां ज्येष्ठम् तस्मात् सर्वौषधमुच्यते अन्नात् भूतानि जायन्ते छातान्यन्नेन वर्धन्ते अद्यतेति च भूतानि तस्मादन्नं तदुच्यत इति तस्माद्वा एतस्मादन्नरसमयात् अन्योन्तर आत्मा प्राणमयः तेनैष पूर्णः सवायेष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य प्राण एव शिरः व्यानो दक्षिणः पक्षः अपान उत्तरः पक्षः आकाश आत्मा पृथिवी पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति प्राणं देवा अनुप्राणन्ति मनुष्या पशवश्च ये प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यते सर्वमेव त आयुर्यन्ति ये प्राणं ब्रह्मोपासते प्राणो हि भूतानामायुः तस्मात् सर्वायुषमुच्यत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मात् प्राणमयात् अन्योन्तर आत्मा मनोमयः तेनैष पूर्णः
स वा एष पुरुषविद एव तस्यः पुरुषविदताम् अन्वयं पुरुषविदः तस्य यजुरे पशिरः ऋग्दक्षिणः पक्षः सामोत्तरः पक्षः आदेश आत्मा अथर्वाङ्गिरसः पुच्छं प्रतिष्ठा तदप्येष श्लोको भवति यथो वाचो निवर्तन्ते प्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कदाचनेति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मान्मनोमयात् अन्योन्तर आत्मा विज्ञानमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्यः पुरुषविदताम् अन्वयं पुरुषविदः तस्य श्रद्धैव शिरः ऋतं दक्षिणः पक्षः सत्यमुत्तरः पक्षः योग आत्मा महपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च विज्ञानं देवाः सर्वे ब्रह्मज्येष्ठमुपासते विज्ञानं ब्रह्म चेद्वेद तस्माच्चेन्न प्रमाद्यति शरीरे पाप्मनो हित्वा सर्वान् कामान् समश्नुत इति तस्यैष एव शारीर आत्मा यः पूर्वस्य तस्माद्वा एतस्मात् अन्योन्तर आत्मानन्दमयः तेनैष पूर्णः स वा एष पुरुषविद एव तस्य पुरुषविदताम् अन्वयं पुरुषविदः तस्य प्रियमेव शिरः मोदो दक्षिणः पक्षः प्रमोद उत्तरः पक्षः आनन्द आत्मा ब्रह्मपुच्छं प्रतिष्ठा तदप्येष श्लोको भवति असन्ने वस भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद सन्तमेनन्ततो विदुरिति तस्यैष एव शारीर आत्मा यः पूर्वस्य अथातोऽनुः प्रश्नाः उथा विद्वानमुं लोकं प्रेत्य कश्चन गच्छति आहो विद्वानमुं लोकं प्रेत्य कश्चित् समश्नुता स्तोकामयत बहुस्यां प्रजा ये ते सतपोतप्यत सतपस्तप्त्वा इदगुं सर्वमसृजत यदिदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सच्चत्यच्चाभवत् निरुक्तञ्चा निरुक्तञ्च निलयनञ्चा निलयनञ्च विज्ञानं च विज्ञानं च सत्यं च नृतं च सत्यमभवत् यदिदं किञ्च तत्सत्यमित्याचक्षते तदप्येष श्लोको भवति असद्वा इदमग्र आसीत् ततो वै तदजायत तथात्मानग् स्वयमकुरुत तस्मात् तत्सुकृतमुच्यत इति यद्वै तत्सुकृतं रसो वै सः रसगह्येवायं लब्ध्वा नन्दी भवति को ह्येवान्यात् कः प्राण्यात्
यदेष आकाश आनन्दो न स्यात् येष ह्येवानन्दयाति यदा ह्येवैष ये तस्मिन् दृश्येनात्मे निरुक्ते निलयने अभयं प्रतिष्ठां विन्दते अतसो भयं गतो भवति यदा ह्येवैष ये तस्मिन्मन्तरं कुरुते आततस्य भयं भवति तत्वेव भयं विदुषो मन्वानस्य तदप्येष श्लोको भवति गोविन्दराजजी भीषास्माद्ध्वातः पवते ईशास्माद्वात भवते ईशास्माद्वात भवते ध्वातः पवते द्वातः भवते द्वातः भवते भीषा ईशास्माद्वातः भवते भीषोदेति सूर्यः भीषोदेति सूर्यः भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च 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 मृत्युर्धावति पञ्चम इति मृत्युर्धावति पञ्चम इति मृत्युर्धावति पञ्चम इति तैषानन्दस्य मीमांसा भवति सैषानन्दस्य मीमांसा भवति सैषानन्दस्य मीमांसा भवति युवा स्यात् साधु युवाध्यायकः युवा स्यात् साधु युवात्याययः युवा युवात्याययः उक्ल ययः वर्ग या यः कार्ग यः ध्यायकः ख पोटको ख इलना ख पोटको ध्यायकः यक ओके युवा स्यात् साधु युवाध्यायकः युवा स्यात् साधु युवात्यायकः युवा स्यात् साधु युवात्यायकः ध्यायकः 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 आशिष्टो दृढिष्टो बलिष्ठः आशिष्टो दृढिष्टो बलिष्ठः आशिष्टो दृढिष्टो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः स एको मानुष आनन्दः स एको मानुष आनन्दः ते ये शतं मानुषा आनन्दाः ते ये शतं मानुषा आनन्दाः ते ये शतं मानुषा आनन्दाः स एको मनुष्य गन्धर्वाणामानन्दः स एको मनुष्य गन्धर्वाणामानन्दः स एक मनुष्य गन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामकतस्य श्रोत्रियस्य चाकामकतस्य ते ये शतं मनुष्य गन्धर्वाणामानन्दाः
ते ये च तं मनुष्यगन्धर्वाणामानन्दाः ते ये स तं मनुष्यगन्धर्वाणामानन्दाः गोपेंद्रन जी ओके जयेंद्रन जी स एको देवगन्धर्वाणामानन्दः एको देवगन्धर्वाणामानन्दः एको गन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य साकामगदस्य श्रोत्रियस्य साकामगदस्य ते ये शतं देवगन्धर्वाणामानन्दाः ते ये सदं देवगन्धर्वाणामानन्दाः ते ये सदं देवगन्धर्वाणामानन्दाः स एकः पितॄणां चिरलोकलोकानामानन्दः स एकपितॄणां च चिरलोकानामानन्दः स एकपितॄणां चिरलोकलोकमानामानन्दः स एकः पितॄणां चिरलोकलोकानामानन्दः स एकपितॄणां चिरलोकलोकानामानन्दः स एकपितॄणां चिरलोकलोकानामानन्दः श्रोत्रियस्य चाकामः तस्य श्रियस्य साकामगदस्य श्रोत्रियस्य साकामगदस्य ते ये शतं पितॄणां चिरलोकलोकानामानन्दाः ते ये सदं पितॄणां चिरलोकलोकानामानन्दाः ते ये सदं पितॄणां चिरलोकलोकानामानन्दाः स एक आजानजानां देवानामानन्दः स एक आजानाजानां देवानामानन्दः स एक आजानजानां देवानामानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य साकामगदस्य श्रोत्रियस्य साकामगदस्य ते ये शतमाजानजानां देवानामानन्दाः ते ये सदमाजान देवानामानन्दाः ते ये सदमाजान जानानां देवानामानन्दः ते ये शतमाजानजानां देवानामानन्दाः ते ये सदमाजान देवानामानन्दः ते ये सदमाजान जानानां देवानामानन्दः நீங்க பிரேக் கொடுக்காதீங்க சேர்ந்து சொன்னாலும் கரெக்டா வந்துடும் ते ये शतमाजानजानां அது ஃபுல்லா ஒரேடியா சொல்லிடணும் சொன்னா சரியா வந்துடும் ते ये शतमाजानजानां देवानामानन्दाः ते ये सदमाजान देवानामानन्दाः ते ये सदमाजान देवानामानन्दाः ते ये शतमाजानजानां ते ये सदमाजान ते ये सदमाजान ते ये शतमाजानजानां देवानामानन्दाः ते ये सदमाजान देवानामानन्दः ते ये सदमाजान देवानामानन्दः स एकः कर्म देवानामानन्दः स एकः कर्म देवानां
नामानन्दः स एककर्म देवानामानन्दः ये कर्मणा देवानपि यन्ति ये कर्मणा देवानपि यन्ति ये कर्मणा देवानपि ये कर्मण देवानपि यन्ति श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य शाकामगधस्य श्रोत्रियस्य शाकामगधस्य ते ये शतं कर्म देवानामानन्दाः ते ये शतं कर्म देवानामानन्दाः ते ये शतं कर्म देवानामानन्दाः स एको देवानामानन्दः स एको देवानामानन्दः स एको देवानामानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य ते ये शतं देवानामानन्दाः ते ये शतं देवानामानन्दाः ते ये शतं देवानामानन्दाः स एक इन्द्रस्यानन्दः स एक इन्द्रस्यानन्दः स एक इन्द्रस्यानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य ते ये शतमिन्द्रस्यानन्दाः ते ये शतमिन्द्रस्यानन्दाः ते ये शतमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः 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 बृहस्पति फ्लाट श्रोत्रियस्य ते மட்டும்தான் மேல நீங்க बृहस्पति சொல்றது श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य ते ये शतं बृहस्पतेरानन्दाः ते ये शतं बृहस्पतेरानन्दाः ते ये शतं बृहस्पतेरानन्दाः स एकः प्रजापतेरानन्दः स एकः प्रजापतेरानन्दः स एकः प्रजापतेरानन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य चाकामः तस्य ते ये शतं प्रजापतेरानन्दाः ते ये शतं प्रजापतेरानन्दाः ते ये शतं प्रजापतेरानन्दाः कुलपंजी स एको ब्रह्मण आनन्दः स एको स एको ब्रह्मण आनन्दः स एको ब्रह्मण आनन्दः श्रोत्रियस्य चाकामः तस्य श्रोत्रियस्य सागामगधस्य श्रोत्रियस्य सागामगधस्य स यश्चायं पुरुषे ससश्चायं पुरुषे सयश्चायं पुरुषे स यश्चायं पुरुषे
स यश्चायं पुरुषे स यश्चायं पुरुषे यश्चासावादित्ये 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 स एकः स एकः स एकः स य एवं वित् स य एवं विद् स य एवं विद् अस्मान् लोकात् प्रेत्य अस्माल्लोकात् प्रेत्य अस्माल्लोकात् एतमन्नमयमात्मानमुपसङ्क्रामति एदमन्नमय आत्मानमुपसङ्क्रमति क्रामति रामदि एदमन्नमय आत्मानमुपसङ्क्रामति एदमन्नमय आत्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एदं प्राणमयमात्मानमुपसङ्क्रामति एदं प्राणमय आत्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एदं मनोन्मय आत्मानमुपसङ्क्रामति एदं मनोन्मय आत्मानमुपसङ्क्रमति संक्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एदं विज्ञानमयमात्मानमुपसङ्क्रामति एदं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति एदमानन्दमयमात्मानमुपसङ्क्रामति एदम् आनन्दमयमात्मानमुपसङ्क्रामति तदप्येष श्लोको भवति तदप्येतश्लोको भवति तदप्येतश्लोको भवति लक्ष्मी सभापति यथो वाचो निवर्तन्ते यथो वाचो यथो वाचो निवर्तन्ते यथो वाचो निवर्तन्ते अप्राप्य मनसा सह अप्राप्य मनसा सह अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् आनन्दं ब्रह्मणो विद्वान् आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च नेति न बिभेति कुतश्चेनेति न बिभेति कुतश्च नेति न बिभेति कुतश्च नेति न बिभेति कुतश्च नेति न बिभेति कुतश्च नेति एतगुं हवा वनतपति एवगुं हवा एतगुं हवा वनतपति एतगुं हवान् न भवति तपति एवगुं हस्वा वन तपति एतगुं हवा वनतपति एतगुं हवा वन तपति एतगुं हवा वन तपति एतगुं हवा वन तपति एतगुं हवा वन तपति
இல்ல இல்ல இல்ல. கிமஹகும் சாதுனா கரவம் किमहकुं साधुना करवम् किमहकुं साधुना करवम् किमहं पापमकरवमिति किमहं पापमकरवमिति किमहं पापमकरवमिति तय एवं विद्वा स एव विद्वा स एवं विद्वा स नेते एवं नेते आत्मानगस्पृणुते नेते आत्मानगुस्पृणुते नेते आत्मानगुस्पृणुते स य एवं विद्वा नेते आत्मानगस्पृणुते स एवं विद्वानेते आत्मानगुस्पृणुते स एवं विद्वानेते आत्मानगुस्पृणुते ஒரு யாதான் சய சய ஏவம் வித்வா நேதே आत्मानगुस्पृणुते स एवं विद्वानेते आत्मानगुस्पृणुते उभे ह्येवैष एते आत्मानगस्पृणुते वैषयेते आत्मानगुस्पृणुते उभे ह्येवैषयेते आत्मानगुस्पृणुते य एवं वेद य एवं वेद इत्युपनिषत् इत्युपनिषत् சேர்ந்து சொல்லுவோமா விஷா ஸ்மாலந்த भीषास्माद्ध्वातः पवते भीषोदेति सूर्यः भीषास्मादग्निश्चेन्द्रश्च मृत्युर्धावति पञ्चम इति सैषानन्दस्य मीमांसा भवति युवा स्यात् साधुयुवाध्यायकः आशिष्टो दृढिष्टो बलिष्ठः तस्येयं पृथिवी सर्वा वित्तस्य पूर्णा स्यात् स एको मानुष आनन्दः ते ये शतं मानुषा आनन्दाः स एको मनुष्यगन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं मनुष्यगन्धर्वाणामानन्दाः स एको देवगन्धर्वाणामानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं देवगन्धर्वाणामानन्दाः स एकः पितॄणां चिरलोकलोकानामानन्दः श्रोत्रियस्य चाकामः तस्य ते ये शतं पितॄणां चिरलोकलोकानामानन्दाः स एक आजानजानां देवानामानन्दः श्रोत्रियस्य चाकामः तस्य
ते ये शतमाजानजानां देवानामानन्दाः स एकः कर्म देवानामानन्दः ये कर्मणा देवा न पियन्ति श्रोत्रियस्य चाकामहतस्य ते ये शतं कर्म देवानामानन्दाः स एको देवानामानन्दः श्रोत्रियस्य चाकामहतस्य ते ये शतं देवानामानन्दाः स एक इन्द्रस्यानन्दः श्रोत्रियस्य चाकामहतस्य ते ये शतमिन्द्रस्यानन्दाः स एको बृहस्पतेरानन्दः श्रोत्रियस्य चाकामहतस्य ते ये शतं बृहस्पतेरानन्दाः स एकः प्रजापतेरानन्दः श्रोत्रियस्य चाकामहतस्य ते ये शतं प्रजापतेरानन्दाः स एको ब्रह्मण आनन्दः श्रोत्रियस्य चाकामहतस्य स यश्चायं पुरुषे यश्चासावादित्ये स एकः स य एवंवित् अस्मा लोकात् प्रेत्य एतमन्नमयमात्मानमुपसङ्क्रामति एतं प्राणमयमात्मानमुपसङ्क्रामति एतं मनोमयमात्मानमुपसङ्क्रामति एतं विज्ञानमयमात्मानमुपसङ्क्रामति एतमानन्दमयमात्मानमुपसङ्क्रामति तदप्येष श्लोको भवति यथो वाचो निवर्तन्ते अप्राप्य मनसा सह आनन्दं ब्रह्मणो विद्वान् न बिभेति कुतश्च नेति एतगुं हवावनतपति किमहगुं साधुना करवं किमहं पापमकरवमिति स य एवं विद्वानेते आत्मानग् स्पृणुते उभेह्येवैष एते आत्मानग् स्पृणुते य एवं वेद इत्युपनिषत् सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 ॐ यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि समक्ष्मपुरुषोत्तम अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष महेश्वर हरिः ॐ तत्सत् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 हरिः ॐ श्रीगुरुभ्यो नमः हरिः ॐ नमस्कार गुरुजी नमस्कार गुरुजी हरि ओम जी नेक्स्ट हरि वीक ओम। वंदे हरि ओम जी। नेक्स्ट मंडे हरि ओम गुरुजी சரி ஓகே ஹரி ஓம் ராஜசேகர் ஜி சொல்லுங்க பிராக்டிஸ் அனுப்பிச்சு விடுங்க ஜி அந்த இதுல அஸ்மா நான் முதல் பாராகிராஃப்ல